ॐ श्रीभगवद्गीता अथ एकादशोऽध्यायः विश्वरूपसन्दर्शनयोगः। अर्जुन उवाच मदानुग्रहया परमं गुह्य मध्यात्मसंज्ञितं यक्त्वा योक्तं वचस्तेन मोहोऽयं विगतो मम। भवाप्यायौ हि भूतानां श्रुतौ विस्तरशो मया त्वक्ताः कमलपत्राक्ष महात्मयामपि चाव्ययम्। एवामेतात् यथात् तत्त्वमात्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपमैश्वरं पुरुषोत्तम। मान्यसे यदि तच्चक्यं मया द्रष्टुमिति प्रभो योगीश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। तस्य मे पार्थरूपाणि शतशोथसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीर्नि च। तस्यादित्यान् वसून् रुद्र नश्यनौ मारुतास्तथा बहून्यदृष्टपूर्वाणि तस्याश्चर्याणि भारत। इहैकस्तं जगत्कृत्स्नं पश्येद्ध्यासचराचरं मम देहे गुडाकेश यच्चन्या द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुमनेनैव स्वचक्षुषा। दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्।